श्रीगणेशाय नमः। अथ श्री ब्रह्मचारिणी स्तोत्र। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां। गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी। अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ। पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी। षोडशी सदा पातु नभो गृहो च पादयो। अङ्गप्रत्यङ्गसततं पातु मे ब्रह्मचारिणी। वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां। प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम्। उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः। नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम्। ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम्। ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम्। ओजोदीप्तविन्दुवहनिमुखराम् ओघत्रयाभ्यर्चिताम्। वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां। बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। हर्यक्षासनसंस्थितां हयमुखात् अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां। हाहाहूहू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां। वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्।
चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशच्छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां दाकिन्यादिभिरावृतां डमरू निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायामाधवसोदरीं मर्कतच्छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु
ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गशततं पातु मे ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखराम् ओघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुखात् अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् डाकिन्यादिभिरावृतां डमरु निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मोहध्वान्तरविप्रभां मधुरिमा
अकारामरालोद्वहां मायामाधवसोदरीं मर्कतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गसततं पातु मे ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम्। ओङ्काराम्बुजसंस्थिताम् उपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखराम् ओघत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां
ब्राह्म्यादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखात् अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हा हा हू हू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां दाकिन्यादिभिरावृतां डमरु निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायामाधवसोदरीं मर्कतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं
निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गशततं पातु मे ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखराम् ओघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुखात् अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् दाकिन्यादिभिरावृतां डमरु निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां
डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायामाधवसोदरीं मर्कतच्छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गसततं पातु मे ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं
प्रेताशनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखराम् ओघत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुखात् अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् दाकिन्यादिभिरावृतां डमरु निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायामाधवसोदरीं मर्कतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा
या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गसततं पातु मे ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखराम् ओघत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुखात् अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोष शूलाक्षपात्राम्बुजां
वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां दाकिन्यादिभिरावृतां डमरु निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायामाधवसोदरीं मर्कतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो
अङ्गप्रत्यङ्गशततं पातु मे ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखराम् ओघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुखात् अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् दाकिन्यादिभिरावृतां डमरू निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायामाधवसोदरीं मर्कतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं
श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमाम् भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकम् कान्तापुत्रधनप्रदं सरसवाग् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गसततं पातु मे ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम्। ओङ्काराम्बुजसंस्थिताम् उपनिषद् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखराम् ओघत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम्। हर्यक्षासनसंस्थितां हयमुखात्
अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रया सुरगणां हारावलीभासुरां हा हा हू हू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकशुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां दाकिन्यादिभिरावृतां डमरू निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायामाधवसोदरीं मरकतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी
धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहम् त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गशततं पातु मे ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखराम् ओघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुखात् अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् दाकिन्यादिभिरावृतां डमरु निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां
नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायामाधवसोदरीं मर्कतच्छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गसततं पातु मे ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखराम्
ओघत्रयाभ्यर्चितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां हर्यक्षासनसंस्थितां हयमुखात् अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां दाकिन्यादिभिरावृतां डमरु निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायामाधवसोदरीं मर्कतत् छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु। दधानाकरपद्माभ्याम् अक्षमालाकमण्डलू देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा या देवी सर्वभूतेषु ब्रह्मचारिणी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां
द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवन्दनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरा त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गसततं पातु मे ब्रह्मचारिणी वेदवक्त्रां चतुर्हस्तां सर्वालङ्कारभासुरां त्रिशूलं चाक्षमालां च पानपात्रं सिताम्बुजां बिभ्रतीं रक्तवसनां करण्डमकुटान्वितां प्रेतासनां स्मरेद्देवीं ब्रह्मचामुण्डिरूपिणीम् उद्यद्भास्करसन्निभां त्रिनयनां वेदाननाब्जां चतुर्हस्तैरम्बुजशूलदां चषकान् संबिभ्रतीं शूलिनः नृत्ताडम्बरधूर्वाहां शिवमयीं प्रेतासनाध्यासिनीं ध्यायेत्तिल्लवनेश्वरीं हृदि सदा श्रीब्रह्मचामुण्डिकाम् ओङ्काराम्बुजसंस्थिताम् उपनिषत् गीतापदानोत्तमाम् ओड्याणादिचतुर्विधोन्नतमहा पीठाधिरूढां शिवाम् ओजोदीप्तविन्दुवहनिमुखराम् ओघत्रयाभ्यर्चिताम् वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् ब्रह्मेन्द्राग्निं मुखामरेडितपदां ब्रह्मांशजातां बृहत् स्थूलं प्रोतनिशुम्भदैत्यहृदयां ब्राह्म्यादिभिः संवृतां बाधाहीनपदप्रदां बुधनुतां बन्धूकरागाम्बरां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् हर्यक्षासनसंस्थितां हयमुखात् अगस्त्यादिपूज्यां हठात् कारध्वस्तबलोच्छ्रयासुरगणां हारावलीभासुरां हाहाहूहू मुखैस्तुतां हुतवहत् ज्वालाभकेशान्वितां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् चातुर्योक्तिविमोहितप्रियतमां चन्द्रार्कवहनीक्षणां चण्डानेकसुरान्तकान्तककरीं चापल्यहीनेष्टदां चारुस्मेरचतुर्मुखां प्रबलदोषशूलाक्षपात्राम्बुजां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् मुक्ताहारमनोहरां मुनिजना भीष्टां मुकुन्दार्चितां मुद्रामुद्रितमुण्डचण्डदनुजां मुक्तिप्रदां मोहिनीं मुग्धां मुग्धविभूषणां मुकुरशत् छायातपत्रामुमां वन्देऽहं विपदं सदा शमयितुं
श्रीब्रह्मचामुण्डिकां दाकिन्यादिभिरावृतां डमरु निध्वानप्रियां डामरीं डिम्भप्रार्थिमहीसुरादिजनता स्तोत्रप्रपञ्चालयां डोलाडम्बरनर्तनेश्वरवाक् प्रोत्साहितां डम्भिनीं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां नम्यां नम्रदिगीश्वरीं नगसुतां नारायणीं नर्तकीं नानारत्नकिरीटकुण्डलधरां नित्यां नितान्तेष्टदां निहारेशधरां निशुम्भशमनीं निर्वैरिणीं निश्चलां वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकां मोहध्वान्तरविप्रभां मधुरिमा अकारां मरालोद्वहां मायामाधवसोदरीं मर्कतच्छायां मनोदूरगां मान्यां माहिषमस्तकस्थितिजुषीं मारप्रियां मातरं वन्देऽहं विपदं सदा शमयितुं श्रीब्रह्मचामुण्डिकाम् एतं स्तोत्रवरं पठन्तु सुधियः सङ्कल्पकल्पद्रुमां भूतप्रेतपिशाचमोहनकरं सर्वापदां नाशकं कान्तापुत्रधनप्रदं सरसवाक् वेगप्रदं सर्वदं दुर्गापाङ्गकटाक्षपातनकरं दुःखाम्बुधेस्तारकम् श्रीब्रह्मचारिणी देव्यार्पणमस्तु।